अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पश्चिमैशिया संघर्षमध्ये प्रधानमन्त्री नरेन्द्र मोदी कुर्यात् मुख्यमन्त्रिभिः समं वार्तां। राज्यानि अन्तरा समन्वयस्य सम्भावितप्रभावस्य अथ सम्भावनानां रणनीतीनां कुर्यात् समीक्षाम् असौ। देशे तैलापूर्तिः निर्बाधगत्या प्रचलिष्यति इति केन्द्रप्रशासनेन कृतं स्पष्टम्। देशे पेट्रोल डीजल इति शिलातैलादीनाम् अस्ति पर्याप्तभण्डारणम्। जनता भ्रामकवार्ताः नैव प्रसारयेत् इति निवेदनम्। तावत् दुष्प्रचाराभियानस्य कृतङ्गता निन्दा। संसदः वित्तसंकल्पनासत्रे अद्य सदनद्वयेपि महत्वपूर्णानि विधेयकानि सन्ति सूचीबद्धानि। राज्यसभायां वित्तमन्त्री उपस्थापयेत् वित्तविधेयकं, तत्रैव लोकसभायां दिवाला और शोधन क्षमता संहिता इत्याख्ये संशोधन विधेयके समाचर्येत चर्चा। पश्चिम बंगाले निष्पक्ष विधानसभा निर्वाचनायोजनाय निर्वाचनायोगस्य बृहत्तमः पदक्रमः। 14 निर्वाचनाधिकारिणां स्थानान्तरणं। तावत् पूर्वमपि हस्तान्तरितङ्गताः आसन् 73 सम्बद्धाः अधिकारिणः। अयोध्यानगरे रामलला स्वरूपस्य जन्मोत्सवस्य भव्यमायोजनम्। श्रीराममन्दिरे विशेष पूजा अर्चनां निध्याय स्थले सुदृढा उपकल्पिता अस्ति सुरक्षा व्यवस्था। अन्ते तावत् डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यम्। ईरान प्रशासनस्य अनुरोधे 10 दिनानि यावत् संयुक्तराज्य अमेरिका देशेन पिहितानि ऊर्जा संयन्त्रेषु आक्रमणानि। ईरान देशेन कथितं संघर्षावसानार्थं संयुक्तराज्य अमेरिका देशस्य प्रस्तावः अस्ति अनुचितः। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्यानाम् अथ केन्द्रशासितप्रदेशानां मुख्यमन्त्रिभिः समम् उपवेशनं कुर्यात्। दृश्यश्रव्यमाध्यमेन जायमाने एतस्मिन् उपवेशने ईरान देशे सञ्जातस्य संघर्षस्य अनन्तरं समागतेषु अन्ताराष्ट्रियप्रसङ्गेषु अथ आर्थिकस्थितिषु चर्चा सम्भाव्यमाना अस्ति। एतस्मिन् सम्बद्धे राज्यानां सज्जतानाम् अथ योजनानां समीक्षामपि भवेत्। आचारसंहितायाः कारणेन येषु 5 राज्येषु विधानसभा निर्वाचनानि निर्धारितानि सन्ति, तावत् तानि राज्यानि एतस्मिन् उपवेशने सहभागितां नैव कुर्युः इति। उपवेशनस्य उद्देश्यं राज्यैः साकं समन्वयस्थापनम् इति अस्ति, येन सम्भाव्यमानेषु प्रभावेषु रणनीतिः सुनिश्चितता भवेत्। इदं प्रथमवारमस्ति यदा प्रधानमन्त्री नरेन्द्र मोदी पश्चिमैशिया संघर्षमाधृत्य मुख्यमन्त्रिभिः साकम् उपवेशनं कुर्यात् इति अवधातव्यमस्ति। संसदः वित्तसंकल्पनासत्रस्य द्वितीयचरणस्य अन्तर्गतम् अद्य उभयोः सदनयोः नैकानि महत्वपूर्णानि विधेयकानि सूचीबद्धानि सन्ति। लोकसभायाः कार्याचरणं प्रश्नकालेन समं भवेत्। सदने एतस्मिन् 25-2000 दिवाला शोधन अक्षमता संहिता संशोधन इत्याख्ये विधेयके चर्चा अग्रे सारिता भवेत्। अथ वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या एतद् विधेयकं पारितं कर्तुं प्रस्तावमपि उपस्थापयेत्। अपरत्र उच्चसदने तत्र नाम राज्यसभायां कार्याचरणं प्रश्नकालेन साकं भवेत्। तत्र ऐषमः विनियोग संख्याक द्वितीये विधेयके अथ ऐषमः वित्तविधेयके अद्यापि चर्चा अग्रे सारिता स्यात्। केन्द्रप्रशासनेन स्पष्टं कृतमस्ति यत् संकटस्य स्थितिः नास्ति। देशे तैलापूर्तिः निर्बाधगत्या प्रचलिष्यति इति। देशे जनेभ्यः पेट्रोल डीजल इति शिलातैलादीनां पर्याप्तभण्डारणमस्ति। केन्द्रप्रशासनेन जनाः निवेदिताः यत् जनता मध्ये भ्रामकवार्ताः नैव प्रसारणीयाः। तावत् केन्द्रप्रशासनेन अत्रान्तरे दुष्प्रचाराभियानस्य निन्दा अपि कृता अस्ति। पश्चिमैशिया क्षेत्रे
प्रवर्तमाने संकटमध्ये वैश्विकोर्जापूर्तिं समाश्रित्य ईरान देशेन महनीयः निर्णयः गृहीतः अस्ति। एतदनु ईरान देशेन कथितं यत् भारतं समेत्य 5 देशेभ्यः स्ट्रेट ऑफ होर्मुज़ इत्येतस्मात् क्षेत्रात् वाणिज्यिकजलपोतानाम् आवागमनं निर्बाधगत्या प्रचलिष्यति। ईरान देशस्य विदेशमन्त्री सैयद अब्बास अराक्ची इत्येतस्य अनुसारं भारत, चीन, रूस, इराक, पाकिस्तान देशानां जलपोताः उक्तजलमार्गस्य प्रयोगं कर्तुम् अर्हन्ति। तत्रैव अन्येषां देशानां जलपोतेषु प्रतिबन्धः भविष्यति। अवधातव्यमस्ति यत् स्ट्रेट ऑफ होर्मुज़ इत्येतस्मात् क्षेत्रात् विश्वस्य भूयोपि 20% यावत् तैलस्य अथ LNG इत्येतस्य आपूर्तिः भवति इति। पश्चिम बंगाल राज्ये निष्पक्षं शान्तियुतं च विधानसभा निर्वाचनं विधातुं निर्वाचनायोगेन बृहत्तमः पदक्रमः उत्थापितः अस्ति। एतस्मिन् क्रमे 14 निर्वाचनाधिकारिणां स्थानान्तरणम् अभवत्। स्थानान्तरणम् इदं 7 जनपदेषु कृतं अस्ति। तावत् पूर्वमपि 73 सम्बद्धाः अधिकारिणः हस्तान्तरितं गताः आसन्। तमिलनाडु राज्ये जायमानात् निर्वाचनात् पूर्वं भारतीय जनता पार्टी इत्येतस्य दलस्य वरिष्ठनेता तिमिल्साई सुन्दरराजन् इत्येषः राज्यस्य वर्तमानप्रशासनम् आक्षिप्तवान्। असौ उक्तवान् यत् राज्ये विधिव्यवस्था प्रतिकूला अस्ति इति। We got only one seat from Chennai. We have to distribute to almost all the districts. And Kanyakumari, we are from the beginning we are more powerful, so we have got more seats from Kanyakumari because its alliance almost 234 belongs to us only. There is no any 27 or 18 or 11. All seats are our seats. Definitely we will win. Issue is issues. Lot of issues. What issue to tell? So it is almost large number of issues. So anti-incumbency is there. Women are not safe. So definitely people are distressed. So definitely we will win. तत्रैव असमराज्ये आगामि निर्वाचनमुद्दिश्य निर्वाचनप्रचारः तीव्रीभूतः। एतन्मध्ये असम जातीय परिषदा अर्थात् AJP इत्येतया गुवाहाटीनगरे पत्रकारसम्मेलनं कृत्वा सनिर्वाचन घोषणापत्रं प्रख्यापितमस्ति। दलाध्यक्षस्य लुरिन् ज्योति गोगोई इत्येतस्य उपस्थितौ प्रकाशिते एतस्मिन् घोषणापत्रे मूलनिवासिनां परिचयः, जनजातीयसुरक्षाः, यूनां शक्तीकरणं च इत्यादयः विषयाः सम्मिलिताः सन्ति। चैत्रनवरात्रस्य उपलक्ष्ये गतदिने दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा सर्वकारीयविद्यालयेषु 10म्यां कक्षायां प्रवेशं प्राप्तवद्भ्यः बालिकाभ्यः द्विचक्रिकाः प्रदत्तवती। उपहारं प्राप्तासु बालिकासु शालीमार बाग इत्याख्यस्य विधानसभाक्षेत्रस्य सर्वेषां सर्वकारीयविद्यालयानां सहस्रसंख्याकाः बालिकाः सम्मिलिताः सन्ति। ध्येयं यत् पीतमपुरा क्षेत्रस्य सर्वोदय विद्यालये आयोजिते द्विचक्रिका वितरण समारोहे मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ कन्यापूजनमपि विहितवती। वाणिज्य सचिवः राजेश अग्रवालः विश्व व्यापार संघटनस्य WTO इत्येतस्य 14 मन्त्रिस्तरीय सम्मेलने पैराग्वे इत्येतस्य अन्ताराष्ट्रिय व्यापारैकिकीकरणस्य उपमन्त्रिणा राजदूतेन पैट्रिसिया फ्रूटोस् इत्यमुना साकं मेलनम् अकरोत्। एतस्मिन् उपवेशने उभौ अपि नेतारौ MC14 इत्येतस्य लक्ष्येषु अथ द्विपक्षीय व्यापारस्य संवर्धमानेषु महत्वपूर्णेषु विषयेषु सार्थकचर्चां कृतवन्तौ। उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्यसौ जॉली ग्रांट विमानस्थानकात् देहरादून पिथौरागढ़ इत्यनयोः मध्ये विमानसेवायाः शुभारम्भं कृतवान्। साम्प्रतम् इयं सेवा पिथौरागढ़ देहरादून इत्यनयोः स्थलयोः मध्ये जायमाना यात्रा केवलम् एकहोरायामेव सम्पूरयिष्यति इति। अत्रावधौ मुख्यमंत्री पुष्कर सिंह धामी इत्येषः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः उड्डयन योजनया क्षेत्रगताय विमानसम्पर्कसौविध्याय नवदिशा मिलिता अस्ति। एतेन सौविध्येन जनाः अल्पमूल्येषु यात्रां कर्तुं प्रभविष्यन्ति। उड़ान योजना 2.0 इत्याख्यस्य अन्तर्गतम् आगामिषु 10 वर्षेषु 100 संख्याकानि विमानस्थानकानि
अथ 200 संख्याकानि उदग्र विमानस्थानकानि विकसितानि भविष्यन्ति इति। जो हवाई सेवा प्रारंभ हो रही है देहरादून से पिथौरागढ़ और पिथौरागढ़ से देहरादून की, इस सेवा के प्रारंभ होने पर मैं सभी सीमांत क्षेत्रवासियों को, प्रदेशवासियों को, सबको मैं बहुत बधाई देता हूँ, शुभकामनाएं देता हूँ। रामनवमी के पावन दिन पर ये सेवा प्रारंभ हो रही है और इसके लिए मैं आदरणीय प्रधानमंत्री श्री नरेंद्र मोदी जी का और हमारे नगर विमानन मंत्री श्री राम मोहन नायडू जी का भी बहुत धन्यवाद करता हूँ। और ये हमारी प्राथमिकता है कि राज्य के हमारे सभी सीमांत क्षेत्र हमारी हवाई सेवा से कनेक्ट हों। पश्चिम एशिया क्षेत्रे स्थितिः चिन्ताकुला अस्ति। एतन्मध्ये संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यं समागतम्। असौ उक्तवान् यत् ईरान प्रशासनस्य अनुरोधे 10 दिनानि यावत् संयुक्तराज्य अमेरिकादेशेन ऊर्जासंयन्त्रेषु आक्रमणानि अवरुद्धानि सन्ति। तावत् ईरान देशेन कथितं यत् संघर्षावसानार्थं संयुक्तराज्य अमेरिकादेशस्य प्रस्तावः नैव उचितः अस्ति। नवदिल्ली स्थिते स्वामीनारायणाक्षरधाम मन्दिरे श्री नीलकण्ठवर्णी महाराज वर्यस्य 8,100 फीट् परिमितायाः उत्तुङ्गप्रतिमायाः प्रतिष्ठापनं विहितम्। एषा प्रतिमा तत्र विश्वे अपि विशालप्रतिमा भविष्यति। एषः मूर्तिमहोत्सवः ब्रह्मस्वरूपस्य महंत स्वामी महाराजवर्यस्य मार्गदर्शने भक्तिभावनया भव्यतया च सम्पन्नताङ्गतः। रामनगरी अयोध्या अद्य रामनवमीति पर्वणः पावने अवसरे भक्तेः आस्थायाः अथ भव्यतायाः अद्भुतसङ्गमपरं साक्षित्वं भजेत। एतदर्थं श्रीरामजन्मभूमिमन्दिरपरिसरे विशेषप्रबन्धाः प्रकल्पिताः सन्ति। तावत् मन्दिरे अनुष्ठानानि समारब्धानि। अवधेयं यत् मध्याह्ने 12 वादने भगवतः रामललास्वरूपस्य जन्मोत्सवः परिपालितः स्यात्। अत्रान्तरे सूर्यकिरणाः रामललास्वरूपस्य मस्तकं प्रकाश्य दिव्यभूतस्य सूर्यतिलकस्य अद्भुतं दृश्यं प्रस्तुष्यन्ति। एतत् अद्भुतं दृश्यं छायाङ्कनमाध्यमेन देशे प्रसारितं स्यात्। एतस्मिन् अवसरे मन्दिरपरिसरे वर्धापनगीतानां प्रस्तुतिः भक्तानां मनांसि रञ्जयेत्। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।